बंशी विभूषित करानवनीरदाभात् पीताम्बरादरुड़बिम्बफलाधरोस्थात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। अथ श्रीकृष्ण जन्माष्टमी व्रतकथा। ओम व्यासोवाच निवृत्ते भारते युद्धे कृतकार्यो युधिष्ठिरः उवाच वाक्यं धर्मात्मा कृष्णं देवकीनन्दनम्। युधिष्ठिर उवाच त्वत्प्रसादेन गोविन्द निहता शत्रवो रणे कर्णश्च निहतः सोऽपि त्वत्प्रसादात् किरीटिना। जेता को युधि भीष्मस्य यस्य मृत्युर्न विद्यते अजेयोऽपि जितः सोऽपि त्वत्प्रसादात् जनार्दन। प्राप्तं निष्कण्टकं राज्यं कृत्वा कर्म सुदुष्करम् आचारो दण्डनीतिश्च राज्यधर्मा क्रियान्विताः। अधुना श्रोतुमिच्छामि व्रते जन्माष्टमी व्रतम्। जन्माष्टमी व्रतम् ब्रूहि विस्तरेण ममाच्युत। कस्मिन् काले समुत्पन्नम् किं पुण्यं को विधि स्मृतः। श्रीकृष्ण उवाच श्रीडुराजन् प्रवक्ष्यामि व्रतानामुत्तमं व्रतम् यतः प्रभृति विख्यातं फलेन विधिनान्वितम्। राजवंश समुत्पन्नै दैत्यै कश्चित् सुपीडिता धाराभारभराक्रांता ब्रह्माणं शरणं ययौ। ज्ञात्वा तदा प्रभुर्ब्रह्मा भूमिं भारसमाहिताम् श्वेतद्वीपं समागत्य सर्वदेवैः समन्वितः। समाहितमतिर्ब्रह्मा मां तुष्टावविशाम्पते स्तुत्या तयाहं सम्प्रीतस्तेषां दृग्गोचरो भवम्। दृष्ट्वा मां प्रणिपत्याशु भक्तिभावसमन्विताः ब्रह्माणः मग्रतः कृत्वा तुष्टा सर्वे दिवौकशः। विजिज्ञपूर्महाभूमेस्तथा भारानुपत्तये उपधार्य तदा लेखान् वचनं चार्वचिन्तयम्। केनोपायेन हन्तव्या दानवा क्षत्रियोद्भवाः स्वधर्मनिरताः सर्वे महाबलपराक्रमाः। ततो निश्चित्य मनसा ब्रह्माणं चाहमब्रुवं वसुदेवो देवकी च प्रजाकामौ पुरा नृप भक्त्या मां भजमानौ तौ तप्तवन्तौ महत्तपः। ततः प्रसन्नः सुप्रीतो याचतं वरमुत्तमम् अब्रुवन्तावपि ततो वरमायासतु किलः। यदि देव प्रसन्नोऽसि त्वादृशो नो भवेत् सुतः। तथेति च मया ताभ्यामुक्तं प्रीतेन सेवया तत्कामपूरणार्थाय सम्भविष्याम्यहं तयोः। दिवौकसोऽपि स्वांशेन सम्भवन्तु सुरस्त्रियः योगमाया च नन्दस्य यशोदायां भविष्यति। देवक्या जठरे गर्भं नयन्तं धाम मामकं तन्निष्कास्य ततस्तूर्णं रोहिण्या जठरे कुरु। इति सन्दिश्यतान् सर्वान् नमन्नन्तर्हितो भवं। ततो देवै समं ब्रह्मा तां दिशं प्रणिपत्य च आश्वास्य च महीं देवीं परं धाम जगामः। ततोऽहं देवकी गर्भ मा विषं स्वेन तेजसा अतेषु षट्सु बालेषु देवक्या अग्रसेनिना कारागृहस्थितायाश्च वसुदेवेन वै सह।
गतिर्धरात्र समये सुप्ति सर्वजने निशि भाद्रमासे कृष्णपक्षे अष्टम्यां ब्रह्मर्क्षसं युजि भाद्रमासे कृष्णपक्षे अष्टम्यां ब्रह्मर्क्षसं युजि सर्वग्रह शुभे काले प्रसन्न हृदयाशये आविरासं निजे नैव स्वरूपेणावनीपते वसुदेवोऽपि मां दृष्ट्वा हर्षशोकपरिप्लुतः भीतः कंसाद्दतितरस्तुष्टोवाच कृताञ्जलिः वसुदेव उवाच अत्यद्भुतमिदं रूपं दुर्दर्शं योगिनामपि त्वत्तेजसारिष्टगृहमभवत्सम्प्रकाशितम् उद्वीजे भगवन् कंसाद् यो मे बालान् घातयत् उपसंहरतस्मात्त्वा मे तद्रूपमलौकिकम् शङ्खचक्रगदापद्म लसत्कौस्तुभमालिनम् किरीटहारमुकुट कर्पूरबलयाङ्कितम् तडिद्वसनसंवेतम् क्वणत्काञ्चनमेखलम् स्फुरद्राजीवताम्राक्षम् स्निग्धाञ्जनसमप्रभम् महामरकतस्वच्छम् कोटिसूर्यसमप्रभम् श्रीकृष्ण उवाच एवं सम्प्रार्थितो राजन् वसुदेवेन वै तदा तेनैव निजरूपेण भूत्वाह प्राकृतशिशुः नयमां गोकुलमिति वसुदेवमचोदयं स मां सम्प्रापयामाश नन्दगोकुलमञ्जसा द्वाराण्युपावृतान्यासन् स्वप्रभावात् स्वयं प्रभो ददौ मार्गं च कालिन्दी जलकल्लोलमालिनी ततो यशोदाशयने न्यस्य चानकदुन्दुभिः तत्रापेकां स्थितां गृह्य दारिकामगमत् पुनः द्वाराण्यः पिहितान्यासान् पूर्ववन्निगडं ततः विन्यस्य पादयोरास्ते शयने न्यस्य दारिकां ततोरुरोदमहता स्वरेणापूर्यसा दिशः यस्यारुदितशब्देन उत्थिता यामिका गृहात् कंसमागत्य चाचक्षुः प्रसूता देवकीति च सोऽपि तल्पात् समुत्थाय भयेनातीव विह्वलः जगामसूतिका गेहे देवक्या प्रस्खलन्नपि दारिकां शयनाद्गृह्य रुदन्त्याश्चैव स्वस्वसुः अपोत्थयच्छिलापृष्ठे सापि तस्य कराच्युता उवाच कंसमाभास्य देवी ह्याकाशगामिनी किं मया हतया मन्द जात कुत्रापि ते रिपुः इत्युक्तः स्वप्यभूत् कंस परमोद्विग्नमानसः आज्ञापयामास ततो बालानां कदनाय वै दानवा अपि बालानां कदनं चक्रुरुद्यताः वनेषु पवनेष्वेव पुरग्रामव्रजेषु च अहं च गोकुले स्थित्वा पूतनां बालघातिनीं स्तनं दातुं प्रवृत्तां च प्राणैरसमसोऽसयम् स्तनं दातुं प्रवृत्तां च प्राणैरसमसोऽसयम् स्तनं दातुं प्रवृत्तां च प्राणैस्सममसोऽसयम् त्रिडावर्तं वकारेष्टं धेनुकं केशिनं तथा अन्यान्यपि खलान् हत्वा स्वप्रभावमदर्शयं ततश्च मथुरां गत्वा हत्वा कंसादिदानवान् ज्ञातीनां परमं हर्षं
कृतवानस्मि सादरं देवकी वसुदेवश्च परिष्वज्य मुदा मम आनन्दजैर्जलैर्मूर्ध्नि सीर्चयामास तूर्नृप तस्मिन् रङ्गवरे मल्लान् आत्वा चाडूरमोख्यकान् गजं कुवलया पीडं कंसभ्रातिरनेकसः एवं हते सुरे कंसे सर्वलोकैककण्टके अन्येषु दुष्टदैत्येषु सर्वलोकमहोत्सवे लोका समुत्सुका सर्वे मां समेत्योच्चुराभृताः कृष्ण कृष्ण महायोगिन् भक्तानाम भयप्रद प्रलयात् पाहि नो देव शरणागतवत्सल अनाथनाथ सर्वज्ञ सर्वभूतहिते रतः किञ्चिद् विज्ञामहे देव तन्नो वक्तुं त्वमर्हसि तव जन्मदिनं लोके न ज्ञातं केनचित् क्वचिद् ज्ञात्वा च तद्दिनं सर्वे कुरुमो जन्मदिनोत्सवं तेषां दृष्ट्वा तु तां भक्ति श्रद्धामपि सुसौहृदं मया जन्मदिनं तेभ्यः ख्यातं निर्मलचेतसां श्रुत्वा तेऽपि तथा चक्रुर्विधिना येन तच्छृणु पार्थ तद्दिवसे प्राप्ते दन्तधावनपूर्वकं स्नात्वा पुण्यजले शुद्धे वाससि परिधाय च निर्वर्त्यावश्यकं कार्यं व्रतसङ्कल्पमारभेत् अद्य स्थित्वा निराहारः सो भूते तु परेहनि भोक्ष्यामि पुण्डरीकाक्ष शरणं मे भवाव्यय गृहीत्वा नियमं चैव संस्थाप्यार्चनसाधनं मण्डपं शोभनं कृत्वा फलपुष्पादिसंयुतं तस्मिन् मां पूजयेद् भक्त्या गन्धपुष्पादिभिः पृथक् उपचारैः षोडशभिर्द्वादशाक्षरविद्यया सद्यः प्रसूतां जननीं वसुदेवं च पूजयेत् बलदेवसमायुक्तां रोहिणीं गुणशोभिनीं नन्दं यशोदां गोपीश्च गोपान् गाश्चैव सर्वशः गोकुलं यमुनां चैव योगमायां च दारिकां यशोदाशयने सुप्तां सद्यो जातां दिगम्बरां सर्वान् सम्पूजयेत् सम्यक् नाम मन्त्रै पृथक् पृथक् सुवर्णरूप्यताम्रार मृत्स्नादिभिरलङ्कृताः प्रतिमा विविधा प्रोक्तास्तासु चान्यतमं यजेत् रात्रौ जागरणं कुर्याद् गीतनृत्यादिभिः सह पुराणैः स्तोत्रपाठैश्च जातनामादिसुत्सवैः शोभूते पारणं कुर्याद् द्विजान् सम्भोजयेत् ततः एवं कृते महाराज व्रतानाव्रतमोत्तमं सर्वान् कामनवाप्नोति विष्णुलोके महीयते मोहान्न कुरुते यस्तु याति संसारगह्वरे अङ्गदेशोद्भवो राजा मित्रजिन्नामनामतः तस्य पुत्रो महातेजः सत्यजित् सत्पथे स्थितः पालयामास धर्मज्ञो विधिवद्रञ्जयन् प्रजाः तस्यैवं वर्तमानस्य कदाचिद्दैवयो गतः पाखण्डैः सह संवासो बभूव बहुवासरं तत्संसर्गात् स नृपति रधर्मनिरतो भवत् वेदशास्त्रपुराणानि विनिन्द्य बहुशो नृपः ब्राह्मणेश्च तथा धर्मे
विद्वेषं परमं गतः। एवं बहुतिथे काले गते भरत सत्तम, कालेन निधनं प्राप्तो यमदूतव संगतः। बद्ध्वा पाशिर्नियमानो यमदूतैयमान्तिकम्, पीडितस्ताड्यमानोऽसौ दुष्टसङ्गवशात्ततः। नरके पतितः पापो यातनां बहुवत्सरम्, भुक्त्वा पापस्य शेषेण पैशाचिं योनिमास्थितः। तृष्णाक्षुधा समाक्रान्तो भ्रमन् स मरुधन्वसु, कस्यचिदथ वैश्यस्य देहमाविश्य संस्थितः। सह तेनैव संयातो मथुरां पुण्यदां पुरीं, समीपे रक्षकैः सोऽथ तस्माद्देहाद् बहिष्कृतः। बभ्राम विपिने सोऽपि ऋषीणामाश्रमेषु च, कदाचिद्दैवयोगेन मम जन्माष्टमी दिने, क्रियमाणां महापूजां व्रतिभिर्मुनिभिर्द्विजैः। रात्रौ जागरणे नैवं नाम संकीर्तनादिभिः, ददर्श सर्वं विधिवच्छुस्रावच हरे कथा। निष्पापो दर्शनादेव शुद्धनिर्मलमानसः, प्रीतदेहं समुत्सृजय विष्णुलोकं विमानगः। मम दूतै समानीतो दिव्यभोगसमन्वितः, मम सान्निध्यमापन्नो व्रतस्यास्य प्रभावतः। नित्यमेव व्रतं चैतत् पुराणे सर्वकालिकम्, गीयेत विधिवत् सम्यक् मुनिभिस्तत्त्वदर्शिभिः। सर्वं कामिकमेवैतत् कृत्वा कामानवाप्नुयात्, एतत्ते सर्वमाख्यातं व्रतानामुत्तमं व्रतम्। मम सान्निध्यकृद्राजन् किं भूय श्रोतुमिच्छसि, मम सान्निध्यकृद्राजन् किं भूय श्रोतुमिच्छसि। जय जय श्रीकृष्णजन्माष्टमी व्रतकथा। नमो ब्रह्मण्डदेवाय गोब्राह्मणहिताय च, जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ॐ तत्सत् श्रीकृष्णार्पणमस्तु।